दोस्तों, आप लोगों को बहुत बहुत नमस्कार। आशा है आप सब लोग स्वस्थ होंगे, मजे में होंगे। महादेव की कृपा आप लोग पे बनी रहे। आज मैं आपके लिए गणेश जी का एक बहुत ही पावरफुल मंत्र का उच्चारण करूंगा, सभी विघ्नों को, ऑब्स्टेकल्स को हटाने में समर्थ है। मंत्र इस प्रकार है। गणपति विघ्न राजो लंब तुंडो गजाननः द्वैमातुश्च हिरंब एक दंतो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद् विश्वं न च विघ्नं भवेत् क्वचित्। इस मंत्र का मैं सावधानी पूर्वक आपके लिए 108 बार मंत्रोच्चारण कर देता हूँ। आपसे बस यही प्रार्थना है कि जब आप ये मंत्रोच्चारण करें या साथ में सुने तो इसको पूरा करके ही उठें, इसको बीच में ना छोड़ें। जिस भी प्रकार का आपका, किसी भी प्रकार का अगर आपका कोई विघ्न चल रहा है तो ये मंत्र के उच्चारण करने से या सुनने से वो विघ्न जरूर वहां से हट जाएगा, उस विघ्न का नाश हो जाएगा गणपति जी की कृपा से। तो आइए शुरू करते हैं मंत्रोच्चारण। गणपतिर्विघ्न राजो लंब तुंडो गजाननः द्वैमातुश्च हिरंब एक दंतो गणाधिपः विनायक चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातुर्धाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्न राजो लंब तुंडो गजाननः द्वैमातुश्च हिरंब एक दंतो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्न राजो लंब तुंडो गजाननः द्वैमातुश्च हिरंब एक दंतो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्न राजो लंब तुंडो गजाननः द्वैमातुश्च हिरंब एक दंतो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लंब तुंडो गजाननः द्वैमातुश्च हिरंब एक दंतो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लंब तुंडो गजाननः द्वैमातुश्च हिरंब एक दंतो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लंब तुंडो गजाननः द्वैमातुश्च हिरंब एक दंतो गणाधिपः विनायकाश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लंब तुंडो गजाननः द्वैमातुश्च हिरंब एक दंतो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लंब तुंडो गजाननः द्वैमातुश्च हिरंब एक दंतो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्न राजो लंब तुंडो गजाननः द्वैमातुश्च हिरंब एक दंतो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लंब तुंडो गजाननः द्वैमातुश्च हिरंब एक दंतो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लंब तुंडो गजाननः द्वैमातुश्च हिरंब एक दंतो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लंब तुंडो गजाननः द्वैमातुश्च हिरंब एक दंतो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्।
गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत्
विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्च काचारो कर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः
द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकाश्च करुणः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्च चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकाश्च चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्च चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकाश्च करुणः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः
द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्च कारचारो कर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्च चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्च चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्च चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्च कारचारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुरश्च हेरम्ब एकदन्तो गणाधिपः
विनायकाश्च चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्च चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वयमातुश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः
चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादश एतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः
द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्च चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हिरम्ब एकदन्तो गणाधिपः विनायकाश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नराजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। गणपतिर्विघ्नो राजो लम्बतुण्डो गजाननः द्वैमातुरश्च हेरम्ब एकदन्तो गणाधिपः विनायकश्चारुकर्णः पशुपालो भवात्मजः द्वादशैतानि नामानि प्रातरुत्थाय यः पठेत् विश्वं तस्य भवेद्वश्यं न च विघ्नं भवेत् क्वचित्। तो देखिए दोस्तों, महादेव की कृपा से हमारा गणेश जी का विघ्नहर्ता मंत्र संपूर्ण हुआ। इसको मैंने सावधानी पूर्वक आपके लिए कम से कम 108 बार उच्चारण कर दिया है ताकि आपको गिनने की जरूरत ना पड़े। इसको आप दिन में 2 बार जरूर सुने, तो जब तक कि आपका जो भी बाधा है, विघ्न है, वो ना हट जाए। इसको दिन में जरूर 2 बार सुने। ज़्यादा लंबा नहीं है, छोटा सा ही मंत्र है। तो जब भी आप फ्री हो, ऑफिस में या घर में, कार चलाते समय, बाइक चलाते समय या बच्चों को स्कूल छोड़ने जाते समय इस मंत्रोच्चारण को जरूर सुने। आशा है इससे आपकी सारी विघ्न और बाधाएं दूर होंगी। और अगर आपको चैनल का कंटेंट पसंद आ रहा है तो कृपया चैनल को लाइक और सब्सक्राइब करें और आगे फॉरवर्ड करें आपके दोस्तों को, रिश्तेदारों को जिनको मंत्रोच्चारण करने में या सुनने में अच्छा लगता है। आप सब लोगों का बहुत बहुत धन्यवाद। हर हर महादेव।